हितां ह्लादैकमयीमनन्यपरतन्त्रां नवरसरुचिरां निर्मितिमादधति भारती कवेर्जयति। काव्यप्रकाशे व्यतिरेकालङ्कारः यः निरूपितः तस्य प्रकरणम् अत्र वर्तते। तत्र उपमानात् उपमेयस्य आधिक्यं व्यतिरेकः उच्यते। व्यतिरेकालङ्कारः उपमानात् उपमेयस्य आधिक्यं भवति। तत्र चत्वारः भेदाः। असीमात्र सहायस्य प्रभूतारी पराभवे अन्यतुच्छजनस्यैव न स्मयोस्य महाधृतेः। अस्मिन् श्लोके व्यतिरेकस्य कथं चत्वारः भेदाः भवन्ति इति प्रतिपादितं। तत्र इव शब्दः प्रयुक्तः वर्तते। तस्मात् इव शब्दादेव औपम्यं बोध्यते, सादृश्यं प्रतिपाद्यते। अतः शाब्दम् औपम्यं तत्र अस्ति। इदानीं यत्र औपम्यम् आर्थं भवति तस्य उदाहरणं दीयते। असीमात्र सहायोपि प्रभूतारी पराभवे नैवान्यतुच्छजनवत् सगर्वोऽयं महाधृतिः। पूर्वस्मिन्नेव श्लोके अंशतः परिवर्तनं वर्तते। अयं यः वर्तते राजा सः अन्यतुच्छजनवत् सगर्वः न भवति, गर्वयुक्तः न भवति। यद्यपि स प्रभूतारी पराभवस्य कर्ता वर्तते, असीमात्र सहायश्चास्ति अस्ति। असीमात्रम् एव सहायः, खड्गः एव भवति सहायकः। यस्य सः अयं महाधृतिः, महती धृतिः धैर्यं यस्य सः अयं वर्णनीयः उपमानभूतः राजा प्रभूतारी पराभवेपि अन्यतुच्छजनवत् सगर्वः न भवति। अत्र अन्यः यः जनः भवति, वर्णनीयात् प्रकृतात् राज्यः भिन्नः यः वर्तते, कश्चित् अन्यः राजा, स गर्वयुक्तः भवति। यदा स प्रभूतान् अरीन् पराभवति। एवं अत्र वर्णनीये राजनि उपमानभूते अप्रस्तुते च अन्यपदेन बोध्ये राजनी।
प्रभूतारी पराभव कर्तृत्वम असीमात्र सहायत्वम च समानः धर्मः अस्ति। अन्यः अपि कश्चन राजा यदा बहून् शत्रून् पराभवति केवलेन खड्गेन अनेकान् शत्रून् पराभवति तदा सगर्वः भवति। किंतु अयं यः वर्णनीयः राजा भवति स सगर्वः न भवति। यद्यपि उभयत्र असीमात्र सहायत्वम असीमात्र करणकत्वम प्रभूतारी जय कर्तृत्वम च समानम अस्ति त अन्यः राजा गर्वयुक्तः भवति अयं गर्वयुक्तः न भवति। एवं वर्णनीयस्य राज्ञः उत्कर्षः प्रतीयते उपमानभूतात् अन्यस्मात् राज्ञः। तत्र अस्मिन् राजनि उत्कर्षस्य कारणं महाधृतित्वम् उक्तं वर्तते। अस्मिन् राजनि महद्धैर्यं वर्तते। तो महद्धैर्य रूपेण कारणेन अत्र गर्वाभावः भवति। किंतु एतद् राज भिन्नः उपमानभूतः यः वर्तते कश्चन राजा तस्मिन् तुच्छत्वं वर्तते। अतः स एतादृश कर्मणि कृते गर्वं प्रदर्शयति। गर्वयुक्तः स भवति कि मया एकेनैव खड्गेन सर्वे शत्रवः पराभूताः व्यापादिताः पराजिताः इति आत्मनः शौर्यस्य प्रशंसां करोति। किंतु अयम राजा खड्गमात्र सहायः सन् प्रभूतारी जयकर्ता सन्नपि सगर्वः न भवति। तो वर्णनीये राजनि गर्वाभावस्य कारणं महती धृतिः वर्तते। अन्य राजनि गर्वयुक्तत्वस्य सगर्वत्वस्य कारणं तुच्छत्वं वर्तते। इत्थम् उपमानगतः यः वर्तते अपकर्षः तस्य कारणं तुच्छपदेन निवेदितम् अस्ति। एवं वर्णनीये राजनि महाधृतित्वं यत् उत्कर्षस्य कारणं वर्तते तत् उत्कर्षस्य कारणं महाधृतित्वम् उक्तं वर्तते। एवं अत्र उत्कर्षापकर्षयोः कारणयोः उक्तिः अस्ति। सर्वं पूर्ववत् वर्तते। विशेषः वर्तते अन्यतुच्छजनवत्। अत्र वति प्रत्ययः तेन तुल्यं चेत् क्रिया चेत् वतिः इति सूत्रेण तुल्यार्थे वति प्रत्ययः वर्तते। तर्हि अर्थः भवति अन्यतुच्छ जनेन तुल्यं स अयं राजा सगर्वः न भवति। अत्र
वति प्रत्ययस्य तुल्यार्थत्वात् तुल्य समान इति अर्थः प्रतीयते। तुल्यः जः भवति तत्र तुल्यता भवति। अतः तुल्यतायाः औपम्यस्य वा प्रतीतिः यत्र तुल्यरूपात् अर्थात् भवति। वति प्रत्ययस्य अर्थः यत्र वर्तते तुल्यमिति। यत् तुल्यं भवति तत्र केनचित् सादृश्यं भवति। अतः सादृश्यस्य अत्र प्रतीतिः वति प्रतिपाद्य तुल्यरूपात् अर्थात् भवति। अत्र तुल्यार्थे वतिः इति आर्थम औपम्यम। पूर्वत्र तु शाब्दम औपम्यम आसीत्, यतो हि पूर्वश्लोके इव शब्दस्य प्रयोगः। अयमेव भेदः। अत्र औपम्यस्य आर्थत्वे अपि चत्वारः भेदाः यत्र संगमयितुं शक्याः सन्ति। अत्र अन्यजनः उपमानं वर्तते। उपमेयः प्रस्तुतः राजा अस्ति। अरिपराभवः खड्गमात्र सहायत्वं समान धर्मः वर्तते। अतः उपमानोपमेययोः उत्कर्षापकर्षयोः द्वयोः कारणयोः यत्र उक्तिः वर्तते। इह यदि अन्यतुच्छजनस्यैव अत्र यदि सगर्वः इति पदं न उच्यते, अत्र महाधृतिः इति पदं यदि न उच्यते, तदा उपमेयगतस्य उत्कर्ष कारणस्य अनुक्तिः भवति। एवमेव यदि तुच्छ पदं न उच्यते, तदा उपमानगतस्य अपकर्ष कारणस्य तुच्छत्वस्य अनुक्तिः भवति। यदि न तुच्छ पदं प्रयुज्यते नापि च महाधृति पदं प्रयुज्यते, केवलम उच्यते नैवान्यजनवत् सगर्वः अयम्। अयं राजा अन्यजनवत् सगर्वः न भवति। तर्हि उपमेयगतोत्कर्ष कारणस्य महाधैर्यस्य उपमेयगतापकर्ष कारणस्य तुच्छत्वस्य च अनुक्तिः भवति। एवं अनुक्तौ त्रयः प्रकाराः यत्र भवन्ति, और यदि तु द्वयोः उक्तिः तदा प्रथमः प्रकारः वति प्रत्ययः तुल्यार्थे वर्तते। तस्मात् आर्थम औपम्यम। अत्रापि आर्थे औपम्ये पूर्ववत् चत्वारः व्यतिरेकस्य प्रकाराः
द्रष्टुं शक्यन्ते। अग्रे वदति यत्र औपम्यम् आक्षिप्तं भवति तत्रापि एते चत्वारः प्रकाराः भवन्ति। तस्य उदाहरणं वर्तते इयं सुनयना दासीकृततामरसश्रिया आननेन अकलंकेन जयतीन्दुं कलंकिनम्। इयं या सुनयना वर्तते नायिका शोभने नयने यस्याः सा सुनयना नायिका इंदुं जयति इंदुं परा भवति। कीदृशम् इंदुं तत्कलंकिनम् नित्यकलंकम् इंदुं। नित्यः भवति कलंकः यस्मिन् तम इंदुं जयति चंद्रम जयति। जयस्य करणं किं वर्तते तो करणम् उच्यते आननेन जयति मुखेन जयति। कीदृशेन मुखेन तर्हि उच्यते अकलंकेन मुखेन। कलंकरहितेन मुखेन कलंकिनम् इंदुं जयति। पुनः कीदृशेन मुखेन तर्हि दासीकृततामरसश्रिया। तामरस शब्दस्य अर्थः कमलं भवति। तो दासीकृतं तामरसं कमलं विग्रह एवं कर्तव्यः। तामरसस्य कमलस्य श्रीः तामरसश्रीः। दासीकृता तामरसस्य श्रीः येन तेन आननेन। अस्याः मुखं कमलस्य श्रियं लक्ष्मीं सौंदर्यं वशीकृतवत्। तो दासीकृत तामरसश्रिया अर्थात विजित कमल शोभेन अकलंकेन आननेन कलंकिनं चंद्रम जयति। अत्र नायिकायाः अत्र या नायिका वर्तते सा उपमेयभूता वर्तते। यह वर्तते चंद्रः यः अस्ति स वर्तते उपमानभूतः। अतः अत्र अर्थतः चंद्रस्य उपमानत्वेन आननस्य उपमेयता गम्यते। तर्हि नायिकायाः आननम् उपमेयम् अस्ति। इंदुः उपमानं वर्तते। तत्र द्वयोः मुखचंद्रयोः आह्लादकत्वादिना साम्यं वर्तते सादृश्यम् अस्ति। चंद्रः अपि कमलस्य श्रियं दासीकरोति। चंद्रे उदिते हि कमलश्रीः विपन्ना भवति।
तो दासीकृत तामर रसश्रीत्वम चंद्रेपि वर्तते आननेपि वर्तते। तर्हि कमलस्य श्री पराजय रूपः साधारण धर्मः उभयोः समानम् अस्ति, उभयोः समानः वर्तते साधारण धर्मः। किन्तु आननस्य चंद्रात् अत्र आधिक्यं प्रतीयते। चंद्रे अपकर्षस्य कारणं वर्तते कलंकित्वम्, आनने उत्कर्षस्य कारणम् अकलंकित्वम्, कलंक रहितत्वं वर्तते। एवं उपमेयगतस्य उत्कर्ष कारणस्य अकलंकत्वस्य उक्तिः अकलंक शब्देन अस्ति। उपमानगतस्य अपकर्षस्य कारणं कलंकित्वं वर्तते, तत् कलंकी पदेन उक्तम् अस्ति। एवं इह उत्कर्षस्य कारणम् अपकर्षस्य च कारणम् उक्तं वर्तते। यदि अकलंकेन इति पदम् अपसार्यते न उच्यते, तदा भविष्यति आननेन कलंकिनम् इंदुम जयति। तर्हि उपमेयगतस्य उत्कर्षस्य यत् कारणं वर्तते अकलंकित्वं, तस्य अनुक्तिः भवति। पुनः यदा आननेन अकलंकेन इंदुम जयति इत्येव कथ्यते, कलंकिनम् इति पदं यदि न प्रयुज्यते, तदा उपमानगतस्य अपकर्षस्य यत् कारणम् कलंकित्वं वर्तते, तस्य अनुक्ति भवति। एवं अनुक्तौ द्वौ प्रकारौ भवतः। यदि अकलंकेन इति पदं कलंकिनम् इति पदं च पदद्वयं यदि यत्र न प्रयुज्यते, केवलम् उच्यते आननेन इंदुम जयति, तदा उपमेयगतोत्कर्ष कारणस्य अकलंकित्वस्य उपमानगतापकर्ष कारणस्य कलंकित्वस्य च अनुक्तिः भवति। एवं अनुक्तौ त्रयः प्रकाराः अत्र संभवन्ति। द्वयोः उक्तौ तु प्रथमः प्रकारः वर्तते एव अत्र आननेन कलंकेन जयतीन्दुम कलंकिनम्। एवं अत्रापि चत्वारः व्यतिरेकस्य प्रकाराः संगमयितुं शक्याः सन्ति। अत्र आननस्य
चंद्रेण सह यत् औपम्यं वर्तते साधर्म्यं तत्साधर्म्यं जयति इति पदेन आक्षिप्तं भवति। जयति इति पदस्य अर्थस्तु पराभवः वर्तते। पराभव कर्तृत्वं तत्रैव शोभते यत्र द्वयोः समानता भवति। युद्धं मैत्री च समानयोः एव भवतः यदि आननं कलंकिनं पराजयते तदा अत्र द्वयोः साम्यम् अवश्यमेव स्यात्। न हि दुर्बलप्रबलयोः अतीव दुर्बलप्रबलयोः युद्धं संभवति। अतः जयति इति पदेन पराभव रूपात् अर्थात् आक्षिप्तः भवति। अत्र औपम्य रूपः पदार्थः। ईवादि शब्द प्रयोगे आर्थम शाब्दम औपम्यम, तुल्यादि पद प्रयोगे आर्थम औपम्यम, और अत्र तु न इव शब्दः प्रयुक्तः नापि तुल्यादि शब्दः प्रयुक्तः, जयति पदम प्रयुक्तम। अतः एतादृशे आक्षिप्ता उपमा मन्यते आलंकारिकैः। तो अत्र इवादि पद विरहेण आक्षिप्ता एव उपमा भवति। एवं यानि त्रीणि उदाहरणानि दत्तानि तत्र प्रत्येकम् उदाहरणे व्यतिरेकस्य चत्वारः अपि प्रकाराः संगमयितुं शक्याः सन्ति। उदाहरणत्रये विशेषः वर्तते यत् प्रथमे उदाहरणे इव शब्द प्रयोगात् साधर्म्यं शाब्दं वर्तते, द्वितीये उदाहरणे ईवार्थे वति प्रत्यय तुल्यार्थे वति प्रत्यय प्रयोगात् औपम्यम आर्थम वर्तते। अत्र तु ईवादि तुल्यादि पद विरहेण आक्षिप्ता एव उपमा वर्तते, औपम्यम आक्षिप्तम अस्ति। एषु त्रिषु उदाहरणेषु श्लेषः नास्ति, नानार्थकः शब्दः नास्ति। एवं अश्लेषे द्वादश व्यतिरेकस्य भेदाः श्लोकत्रयेण प्रदर्शिताः। अग्रे श्लेषे सति श्लेषमूलकस्य व्यतिरेकस्य द्वादश भेदाः प्रदर्श्यन्ते। तत्र अस्ति जितेन्द्रियतया सम्यक् विद्यावृद्धनिषेविनः अतिगाढगुणस्यास्य नाब्जवद्भङ्गुराः गुणाः। अस्य कस्यचित् वर्णनीयस्य राज्ञः ये गुणाः सन्ति ते गुणाः भंगुराः भंजनशीलाः नाशशीलाः नश्वराः न सन्ति। अस्मिन् राजनि ये गुणाः धैर्यादयः गुणाः सन्ति
ते नस्वराः न सन्ति। कीदृशस्य राज्ञः तो सम्यक विद्यावृद्ध निषेविनः। यह राजा विद्यावृद्धान सम्यक रूपेण निषेवते। यह वृद्धान निशेषेण सेवतेत वृद्धोपासकस्य तत्रापि के वृद्धाः न वयसा वृद्धाः अपितु विद्यावृद्धाः ये भवन्ति। येषु विद्यायाः वृद्धि वर्तते ते विद्यावृद्धाः यद्यपि तरुणाः अथवा बालाः तान् विद्यावृद्धान् अयं राजा उपासते निसेवते। पुनश्च अयं राजा जितेन्द्रियतया जितेन्द्रियः वर्तते। जितानि इन्द्रियाणि स्वायत्तीकृतानि इन्द्रियाणि येन स जितेन्द्रियः तस्य भावः जितेन्द्रियता तया जितेन्द्रियत्वेन अयं राजा वर्तते। अतः सम्यक विद्यावृद्ध निषेविनः अस्य राज्ञः जितेन्द्रियत्वेन धैर्यादयः गुणाः भंगुराः न भवन्ति। यतो हि गुणा राजा पुनः कीदृशः अस्ति अति गाढ़ गुणस्य अतीव गाढ़ाः स्थिराः नित्याः यस्य धैर्यादयः गुणाः सन्ति तस्य अति गाढ़ गुणस्य अस्य धैर्यादयः गुणाः भंगुराः न सन्ति। कस्यैव भंगुराः न सन्ति तो अब्जवत्। अब्जम कमलम तद्वत् कमलस्य इव। कमलस्य जे गुणाः भवन्ति कमल पक्षे गुण पदस्य अर्थः भविष्यति तन्तवः। कमलनाले जे दीर्घाः अति सूक्ष्माः तन्तवः सन्ति तेपि गुणपदेन उच्यन्ते। एवं राजपक्षे गुणशब्दस्य अर्थः वर्तते धैर्यादि गुणाः। कमलपक्षे गुणशब्दस्य अर्थः वर्तते तन्तुः कमलतन्तुः। तो कमलतन्तुः यः भवति कमलसूत्रं यत् भवति तत् अतीव भंगुरं भवति। झटिति स्पर्शमात्रेण त्रुट्यति। तो कमलस्य गुणाः तन्तवः यथा भंगुरा भवन्ति तथा अस्य राज्ञः गुणाः भंगुराः न सन्ति। यतो हि अस्य गुणाः यति गाढ़ाः सन्ति स्थिराः सन्ति नित्याः सन्ति। अयं राजा जितेन्द्रियः वर्तते। अतः जितेन्द्रियं पुरुषं कदाचिदपि धैर्यादयः गुणाः न त्यजन्ति। विद्यावृद्धान् अयं निषेवते च। एवं अत्र गुणशब्दस्य श्लिष्टत्वं वर्तते। गुणशब्दस्य तन्तुपरत्वं तन्तुबोधकत्वं वर्तते अब्जपक्षे। राजपक्षे तु धैर्यादि गुणबोधकत्वम् अस्ति। अत्र अब्जवत् इत्यत्र वति प्रत्ययः षष्ठ्यन्तात् अब्जस्य इति उपमानवाचकात् पदात् ईवार्थे वर्तते। वति प्रत्ययः अत्र तत्र तस्यैव इति सूत्रेण ईवार्थे वर्तते।
अतः इवार्थकेन वतिना अत्र उभयोः कमल नृपयोः सादृश्यम् औपम्यं बोध्यते। तत्र कमलात् कमलरूपात् उपमानात् अत्र राज्ञः उत्कर्षः प्रतीयते। उत्कर्षः यत्र बोधितः भवति, फलितः भवति। राजनिष्ठाः गुणाः उत्कृष्टाः सन्ति। राजनिष्ठाः गुणाः उत्कृष्टाः सन्ति। उपमानभूत कमलनिष्ठाः गुणाः भंगुराः सन्ति। कमल गुणापेक्षया राजगुणः उत्कृष्टः। तो उत्कर्षस्य कारणं वर्तते अतिगाढ़त्वम्। उपमेयभूत राजगुणेषु उत्कर्षस्य कारणं वर्तते अतिगाढ़त्वम्। एवं उपमानभूत गुणेषु तंतुरूपेषु गुणेषु वर्तते भंगुरत्वम्। एवं उपमानगतापकर्षस्य कारणं भंगुरत्वम्। उपमेयगतगुणस्य उत्कर्षस्य कारणम् अतिगाढ़त्वं च शब्दतः उपात्तं वर्तते। अतः द्वयोः उत्कर्षापकर्षयोः उक्तिः अस्ति। अतिगाढ़ इति पदं यदि न प्रयुज्यते तो अस्य राज्ञस्य गुणाः अब्जवद्भंगुराः न सन्ति इत्येव उच्यते। तदा उपमेयगतोत्कर्षकारणस्य अतिगाढ़त्वस्य अनुक्तिः भवति। एवं भंगुराः इति पदं न उच्यते। अतिगाढ़ गुणस्यास्य नाब्जवत् गुणाः भवन्ति एतावदेव उच्यते। तर्हि उपमानगतस्य अपकर्षस्य कारणं भंगुरत्वम् अस्थिरत्वम् अनुक्तं भवति। यदि अतिगाढ़ इत्यपि पदं न प्रयुज्यते, भंगुर इति अपि पदं न यदि न प्रयुज्यते, तदा अस्य गुणाः अब्जवत् न सन्ति इति वाक्यं निर्मीयते। तदा उत्कर्षापकर्षयोः उभयोः अपि अनुपादानम् अत्र सिद्ध्यति। एवं गुणपदे अत्र श्लेषः। अतएव उक्तम् अत्र युवार्थे वतिः प्रत्ययः अस्ति। गुणशब्दः श्लिष्टः वर्तते। औपम्यं च अत्र सादृश्यम् औपम्यं शाब्दं वर्तते। इवार्थकेन वतिना अत्र शब्दतः बोध्यं वर्तते। यत्र आर्थम औपम्यं भवति श्लेषः अपि भवति। तस्य उदाहरणं दीयते। अखण्डमण्डलः श्रीमान् पश्यै स पृथिवीपतिः न निशाकरवज्जातु कलावैकल्यमागतः।
अयम पृथिवीपतिः यः अस्ति स श्रीमान् श्रीसम्पन्नः वर्तते। अखण्डमण्डलः अस्ति। अखण्डं वर्तते मण्डलं। राज्यं यस्य स अखण्डमण्डलः अस्ति। मण्डलपदं राजपक्षे राज्यपरम्। अतः एष पृथिवीपतिः निशाकरवत् चन्द्रवत् जातु कदाचिदपि कलावैकल्यं कलायाः वैकल्यं राहित्यं न आगतः। चन्द्रः कलाविकलः भवति कृष्णपक्षे, स सदा अखण्डमण्डलः न भवति, किन्तु अयं पृथिवीपति अखण्डमण्डलः वर्तते। अतः अयं निशाकरवत् कदाचिदपि नास्ति। अत्र मण्डलपदं श्लिष्टम् अस्ति। एवं च कला शब्दः अपि श्लिष्टः वर्तते। मण्डल शब्दः राज्यस्य बोधकः। मण्डल शब्दः बिम्बस्यापि बोधकः वर्तते। तो चन्द्रः यः वर्तते स तु खण्डमण्डलः कदाचित् भवति, अयं तु अखण्डमण्डलः। चन्द्रः कृष्णपक्षे कलानां षोडशभागानां वैकल्यं प्राप्नोति, अभावं प्राप्नोति, किन्तु अत्र कलानां नृत्य गीतादीनां चतुष्षष्टिकलानां चतुष्षष्टिसंख्यकानां चित्रादि कलानां कौशलानां वैकल्यं राजनि कदाचिदपि न भवति। एवं अस्मिन् उदाहरणे मण्डल शब्दः कला शब्दः श्लिष्टः वर्तते। अतः श्लेषमूलकः अत्र व्यतिरेकः वर्तते। कला शब्दस्य श्लेषम् आदाय काव्यप्रकाश यत्र कृता यत्र लिखितं कि कला शब्दः चतुष्षष्टि कलापरः अपि वर्तते, चित्रादि कौशलपरः वर्तते। एवं च चन्द्रस्य यः षोडशः अंशः तस्यापि कला शब्दः बोधकः अस्ति। तर्हि अत्र उच्यते कला शब्दः श्लिष्टः। तो कला वैकल्याभावः राजनी उक्तः अस्ति। कला वैकल्यं निशाकरे च उक्तं वर्तते। एवं कला वैकल्यं निशाकरे अपकर्षस्य कारणम् उक्तम्। कला वैकल्याभावः न इति पदेन उत्कर्षस्य कारणं राजनी उक्तम्। पृथिवीपति यः राजा स उपमेयः, तस्य उत्कर्षस्य कारणं वर्तते कला वैकल्यस्य अभावः, नित्यकलावत्वम् उत्कर्षस्य कारणम्। एवं च निशाकरस्य अपकर्षस्य कारणं वर्तते कला वैकल्यम्। यद्यपि कला शब्दस्य उभयपक्षे अर्थौ भिन्नौ, तथापि पूर्वमेव प्रतिपादितं श्लेषभित्तिका भेदाध्यवसायेन ऐक्यम् अत्र अस्ति। अत्र निशाकरवत् अत्र वति प्रत्ययः वर्तते, तेन तुल्यं क्रिया चेत् वतिः। अतः निशाकरेण तुल्यं कला वैकल्यं न आगतः। अतः अत्र तुल्यार्थे वतिः वर्तते,
तो वति प्रत्ययेन अत्र तुल्यः अर्थः प्रतीयते। पुनः तुल्यात् अर्थात् औपम्यस्य सादृश्यस्य प्रतीतिः भवति। अतः अत्र आर्थम् औपम्यं वर्तते, कला शब्दः श्लिष्टः। अत्रापि पूर्ववदेव उत्कर्ष कारणस्य अपकर्ष कारणस्य च अनुक्तौ द्वयोः एकतरस्य उक्तौ द्वयोश्च उक्तौ चत्वारः भेदाः व्यतिरेकस्य द्रष्टुं शक्यन्ते। विशेषः वर्तते अत्र आर्थम् औपम्यं वर्तते। अत्र प्रसंगतः कथयति अयं यः व्यतिरेकः भवति स माला व्यतिरेकोऽपि भवति। यत्र एकस्मिन् उपमाने यत्र एकस्मिन् उपमेये अनेकेषाम् उपमानानाम् आधिक्यं वर्ण्यते तत्र माला व्यतिरेकः भवति। यथा माला प्रस्तुपमा भवति, तो माला प्रस्तुपमावत् माला व्यतिरेकः अपि यत्र संभवति। और तस्यापि भेदाः एवं ऊह्याः तर्कनीयाः, ऊह वितर्के तर्कनीयाः विचारणीयाः इति काव्य प्रकाशकारः वदति। माला प्रस्तुपमावत् माला व्यतिरेकः अपि भवति। अतः माला व्यतिरेकस्यापि ये भेदाः सन्ति, अर्थात् द्वयोः धर्मयोः उत्कर्षापकर्ष कारणयोः क्वचित् उक्ति भवति, क्वचित् एक अन्यतरस्य उक्तिः भवति, क्वचित् द्वयोः अनुक्ति भवति। एवं प्रकारेण तस्यापि भेदाः स्वयं विचारणीयाः इति काव्य प्रकाशकारस्य कथनम् अस्ति। दिङ्मात्रम् उदाह्रियते कथयति दिक्प्रदर्शनार्थम् एकम् उदाहरणं दीयते यत्र श्लेषः वर्तते एवं च माला व्यतिरेकः अस्ति। हरवन्न विषम दृष्टिः हरिवन्न विभो विधूत वितत वृषः रविवन्न चाति दुःसह करतापित भूः कदाचिदसि। कश्चन राजा अत्र स्तूयते। कश्चित् कवि राजानं स्तौति। स वदति कि त्वं कदाचिदपि न यसि न भवसि। कीदृशं? तो हरवत विषम दृष्टिः त्वं न भवसि। तव दृष्टिः तव ज्ञानं विषमं न भवति। विषमा वर्तते दृष्टिः ज्ञानं यस्य स विषम दृष्टिः त्वं न भवसि। यथा हरः शिवः विषम दृष्टिः भवति, असमसंख्याक दृष्टिः भवति। विषमाः असमसंख्याकाः दृष्टयः नेत्राणि यस्य सः विषम दृष्टिः हरः भवति। तत्र हरस्य त्रीणि लोचनानि सन्ति। यतः विषम दृष्टित्वं यथा हरे भवति तथा त्वयि विषम दृष्टित्वं नास्ति। अर्थात तव दृष्टि समाना वर्तते। समान रूपेण भवान् सर्वान् पश्यति। शत्रु भवेत्, मित्रः भवेत्, स्वकीयः भवेत्, परकीयः भवेत्, समाना भवदीया दृष्टि। अत्र विषम शब्दः अथवा विषम दृष्टि शब्दः श्लिष्टः वर्तते। हर पक्षे लोचनपरः विषम संख्यापरश्च अर्थः। एतत् पक्षे तु असमवाचकः दृष्टि शब्दः ज्ञानपरः। हे विभो हरिवत न विधूत वितत वृषः। हरिवत न भवान
हरिवत् त्वं न भवसि विष्णु इव त्वं न भवसि। कारणं तत्र विष्णुतुल्यः त्वं न भवसि। विधूत वितत वृषः विधूताः पराजिताः कंपिताः वा स्ववशे कृताः वितताः विशालाः विस्तीर्णाः वृषाः बलिवरदाः येन सह वितत विधूत वितत वृषः वर्तते हरिः कृष्णः सप्त दुर्दान्तान् बलिवरदान् नियंत्र्य नागनजितिम उवाह नागनजित्या सह विवाहं कृतवान्। एवं च वृषभासुरः यः वर्तते सोऽपि कृष्णेन हतः। अतः कृष्णः वितत विधूत वितत वृषः वर्तते हरिः। किंतु त्वं वितत विधूत वितत वृषः न वर्तसे कदाचिदपि नासि। यतो हि वृष शब्दः राजपक्षे धर्म रूपम अर्थम वदति कि त्वया धर्मस्य तिरस्कारः न क्रियते। न विधूतः विततः वृषः धर्मः येन सह। इत्थं वृष शब्दः श्लिष्टः हरिपक्षे वृषभपरः राजपक्षे च धर्मपरः वर्तते। एवं रविवत् न च अति दुःसह करतापित भूः। रविः ज भवति स स्वकीयैः अति दुःसहैः करैः किरणैः भुवं तापयति। अति दुःसहैः करैः तापिता भूः पृथ्वी येन सह अति दुस्सह करतापित भूः रवि भवति। तद्वत् भवान् अति दुस्सह करतापित भूः न कदाचिदस्ति। तो राजपक्षे कर शब्दस्य अर्थः भविष्यति राजभागः। कर रूपेण यत् धनं दीयते तत् कर शब्दः यत्र राजदेयस्य अंशस्य बोधकः वर्तते। टैक्स इति हिंदी भाषायाम् उच्यते। तर्हि दुःसहेन करेण तापिता मने पीड़िता भूः अर्थात पृथ्वी निष्ठाः प्रजाः येन सह दुःसतापित करभूः त्वं न भवसि। सूर्यः असह्यैः किरणैः पृथ्वीं संतापयति। त्वम् असह्यैः करैः असह्यैः बलिभिः राजग्राह्य भागैः भुवं प्रजां न पीडयसि। तो एवं अत्र कर शब्दः विषम कर शब्दः वृष शब्दः विषम दृष्टि शब्दश्च श्लिष्टः वर्तते। एकः एव उपमानभूतः वर्णनीयः अस्ति राजा। अस्मिन् राजनि हरात् हरेः रवेश्च आधिक्यम् अत्र गम्यते आधिक्यम् अत्र प्रतीयते। हरवत् हरिवत् रविवत् इत्यत्र वति प्रत्ययः तुल्यार्थे वर्तते। हरिणा तुल्यः त्वं हरिणा तुल्यं कदाचिदपि न भवसि। त्वं हरेन तुल्यं कदाचिदपि न भवसि। त्वं रविणा तुल्यं कदाचिदपि न
भवसि। रवितुल्यं त्वदीयं कर्णम नास्ति, रवितुल्या त्वदीया क्रिया नास्ति। तेन तुल्यं क्रिया यदा भवति तदैव अत्र वति प्रत्ययः वर्तते। तो तुल्यार्थे यत्र वति विषमादयश्च शब्दाः श्लिष्टाः सन्ति, एवं यह श्लिष्ट शब्द निबन्धनः व्यतिरेकः माला व्यतिरेकः वर्तते। यथा एकस्मिन् सूत्रे नाना पुष्पाणि ग्रथितानि भवन्ति, तथैव एकस्मिन् राजरूपे उपमेये नानोपमानानाम् नानोपमानेभ्यः आधिक्यस्य प्रतीतिः भवति। इत्थम् अत्र माला व्यतिरेकः तत्रापि अर्थम् औपम्यं यत्र तत्प्रतिपादितम्। अग्रे यत्र श्लेषः भवति तत्र आक्षिप्तम् औपम्यं यत्र वर्तते तस्य उदाहरणं वर्तते नित्योदितप्रतापेन त्रियामामीलितप्रभः भास्वतानेन भूपेन भास्वानेश विनिर्जितः। अत्र उच्यते कि अनेन भूपेन भास्वान् अर्थात सूर्यः निर्जितः। केन भूपेन तो भास्वता प्रभावता अनेन भूपेन भास्वान् सूर्यः विनिर्जितः। अयं कीदृशः वर्तते तो नित्योदित प्रतापः। नित्यः उदितः वर्तते प्रतापः पराक्रमः यस्य नित्यः नित्यम् उदितः वर्तते यस्य राज्ञः पराक्रमः प्रतापः कदाचिदपि अस्तं न गच्छति। त नित्योदित प्रतापेन भूपेन अनेन एष सूर्यः जः आकाशे वर्तते स निर्जितः। सूर्यः कीदृशः वर्तते तो त्रियामामीलित प्रभा। त्रियामा शब्दस्य अर्थः भवति रात्रिः। त्रियामायां रात्रौ मीलिता भवति प्रभाजस्य। सूर्ये रात्रौ न भासते तस्य प्रभा रात्रौ मीलिता भवति। किंतु अस्य यः प्रतापः वर्तते स रात्रौ अपि उदितः वर्तते। पराक्रमः तस्य शत्रुभिः रात्रौ अपि गीयते। अतः अयं नित्योदित प्रतापः विद्यते। अत्र प्रताप शब्दः यः वर्तते स श्लिष्टः। प्रकृष्टः तापः प्रतापः इति प्रकृष्ट तापबोधकः। प्रताप शब्दश्च पराक्रम बोधकः। अतः श्लेषः अस्ति। एवं त्रियामामीलित प्रभः इति वर्तते सूर्यस्य विशेषणं, किंतु राजपक्षेपि अर्थवशात् योजयितुं शक्यते। त्रियामायाम् अपि अमीलिता प्रभा यस्य स त्रियामामीलित प्रभा। अत्र अस्मिन् राजनि सूर्यापेक्षया उत्कर्षः प्रतीयते। तो सूर्यस्य अपकर्षस्य कारणं वर्तते त्रियामामीलित प्रभत्वं, रात्रौ प्रभायाः हीनता। राजनि उत्कर्षस्य कारणं वर्तते नित्योदित प्रतापत्वम्। एवं द्वयोः उक्तिः उत्कर्षापकर्ष कारणयोः उक्तिः वर्तते। द्वयोरन्यतरस्य उक्तौ द्वयोः वा अनुक्तौ व्यतिरेकस्य प्रकाराः चत्वारः अत्रापि योजयितुं शक्यन्ते। अत्र विनिर्जित शब्दः उक्तः। तो निर्जित शब्देन अत्र सादृश्यम् औपम्यं राज्ञः
धर्मांतरेण सूर्येन सह साधर्म्यम आक्षिप्यते अत्र हि आक्षिप्तेव उपमा वर्तते। तत्र भास्वता इति उक्तम, तो भास्वता पदेन पदेपि श्लेषः यत्र वर्तते। भास्वान् सूर्यः अपि भवति, भायुक्तः सूर्यः अपि भवति, भास्वान् अयमपि प्रभाववान् राजा अपि वर्तते। अत्र भास्वतेति श्लिष्टः, भास्वतेति उपलक्षणम् अस्ति नित्योदित प्रतापेन, यत्र प्रतापादि प्रताप शब्दस्यापि उपलक्षणम् अस्ति। एवं औपम्यं यत्र आक्षिप्तं भवति तस्य उदाहरणं दत्तं वर्तते। पुनः अग्रे उच्यते औपम्यं कुत्रचित् अन्येन प्रकारेणापि आक्षिप्तं भवति। निर्जित जयति इत्यादि पद प्रयोगे औपम्यम आक्षिप्तं भवति, किंतु क्वचित श्लिष्ट विशेषणम यत्र भवति तो निर्जित इत्यादि जयति इत्यादि पदानां प्रयोगेपि औपम्यम आक्षिप्तं भवति। तो श्लिष्ट विशेषण महिम्ना आक्षिप्तं यत्र भवति औपम्यम, तस्य उदाहरणं दत्तं वर्तते। स्वच्छात्मता गुणसमुल्लसितेन्दु बिंबम बिंब प्रभाधरमकृत्रिम हृदय गंधम यूनामतीव पिबतां रजनीषु यत्र तृष्णां जहार मधुनानन मंगनानाम्। अत्र वसंत कालस्य वर्णनम् अस्ति। तत्र उच्यते यत्र वसन्ते, वसंत काले, मधु यत् वर्तते, मद्यम यत् वर्तते, तत् यूनां तृष्णां जहार। युवानः एतावत् मद्यं पीतवन्तः येन मद्य विषया या पिपासा आसीत् सा शांता अभवत्। तो अतीव पिबताम् अत्यधिकं पानं कुर्वतां यूनां या तृष्णा वर्तते तां तृष्णां मधु जहार। मद्यम हृतवत्, तो यत्र वसंत काले मधु रजनीषु रात्रिषु अतीव पिबताम् अतिपानं कुर्वतां युवकानां तृष्णां पिपासां जहार। कीदृशं तत् मधु वर्तते? मधु अतीव स्वच्छं वर्तते, निर्मलं। चषके गृहीतं मद्यम अतीव स्वच्छं वर्तते, अतः तत्र चंद्रस्य प्रतिबिंबं भवति। चषकनिष्ठे मधुनि चंद्रः प्रतिबिंबते, यतो हि मधु स्वच्छं वर्तते। कीदृशं मधु? तो स्वच्छात्मता गुण समुल्लसितेन्दु बिंबम। स्वच्छात्मता रूपः निर्मलता रूपः यः गुणः वर्तते, तेन गुणेन सम्यक् रूपेण उल्लसितं भवति इंदुबिंबम चंद्रबिंबम, यस्मिन् तादृशं मधु तृष्णां जहार। पुनः कीदृशं मधु? तो बिंब प्रभाधरम तन्मधु तत्मधु मद्यम रक्तवर्णं वर्तते। बिंब नामकम् एकं फलं भवति, तत्फलं यथा रक्तं भवति, बिंबस्य या प्रभा वर्तते, तो तस्याः बिंब प्रभायाः धरं वर्तते, धारकं वर्तते मधु। बिंब फलवत् रक्तम। पुनः कीदृशं?
तो अकृत्रिम हृदय गंधम, अकृत्रिमं स्वाभाविकं हृद्यं च हृदयस्य प्रियं च अकृत्रिमः स्वाभाविकः हृदयः हृदयप्रियश्च गन्धः यस्मिन् वर्तते मधु एतादृशं वर्तते स्वाभाविकः सुगन्धः तत्र अस्ति। एवं स्वच्छात्मता गुणेन यत्र चंद्रबिंबं प्रतिबिंबितं वर्तते यत् मधु बिंबफलवत् रक्तवर्णम् अस्ति यत्र अकृत्रिमः हृद्यः गन्धः वर्तते तादृशं मधु यूनां तृष्णां जहार, किंतु युवानः ये सन्ति ते मधु अपि पिबन्ति एवं स्वकीयानां प्रियतमानां मुखम अपि पिबन्ति, मुखम अपि चुम्बन्ति पिबन्ति। तो आननं यत् वर्तते तत् आननम् अंगनानाम् आननं तु तृष्णां न जहार। यूनाम् आनन पान विषया या वर्तते तृष्णा सा न समाप्ता। मधु विषया तृष्णा तु समाप्ता, किंतु आननम् एतादृशं स्वाभाविकं वर्तते, पुण्यैकलभ्यं वर्तते आननं। मुखम् अंगनानाम् आननं पुण्येनैव लभ्यते, मधु तु सर्वजन सुलभं भवति। अतः आननं ततोपि उत्कृष्टं वर्तते। अतः आननपानात् तृप्तिः यूनां न जाता। तो अंगनानाम् आननं यूनां तृष्णां न जहार। आननम् अपि कीदृशं वर्तते, तो मुखम अपि अतीव स्वच्छम् अस्ति, स्वच्छता गुणः वर्तते। तो कपोल भागे स्वच्छता गुण कारणात् आननेपि चंद्रस्य प्रतिबिंबं भवति। तो स्वच्छात्मता गुणेन समुल्लसितं भवति, प्रतिबिंबितं भवति इंदुबिंबं यस्मिन् तादृशम् आननम्। एवं बिंब प्रभाधरम, बिंबस्य जा प्रभा भवति कांतिः तदवत रक्तवर्णः अधरः यत्र वर्तते। अत्र अर्थः कर्तव्य बिंब प्रभाइव अधरः यस्य अथवा यस्मिन् तादृशम् आननं बिंब प्रभा धरम वर्तते। अंगनानां सुंदरीनाम् आनने स्वाभाविकः सुगन्धः वर्तते, प्रियः सुगन्धः वर्तते। न तु तांबूल सेवनेन अथवा अन्य सुगंधित द्रव्य सेवनेन तेषां मुखे सुगन्धः वर्तते। अतः अकृत्रिम हृदय गंधम आननम् अपि वर्तते। इत्थम् अत्र समानं विशेषणं दत्तं। मधुनः अपि त्रीणि विशेषणानि समानानि सन्ति, आननस्यापि समानानि सन्ति। यतो हि स्वच्छात्मता गुणसमुल्लसितेन्दु बिंबं बिंब प्रभाधरम अकृत्रिम गंध्य हृद्यम अत्र उभयत्र समानं विशेषणम्। एतद् विशेषणत्रयं हि उभयत्र मधुनि आनने च योजयितुं शक्यम्। तर्हि अत्र श्लिष्टं वर्तते विशेषणम्। स्वच्छात्मता गुणसमुल्लसितेन्दु बिंबम् इत्यादि विशेषणत्रयं द्व्यर्थकं भवति, उभयत्र भवति। अतः श्लिष्ट विशेषणवशात् अत्र मधुनः
आननस्य च औपम्यं साधर्म्यं गम्यं भवति, आक्षिप्तं भवति। तो श्लिष्ट विशेषण वसादपि सादृश्यम अत्र आक्षिप्तम। अत्र सादृश्यम साधर्म्यम वा साधारण धर्म प्रयुक्तम वर्तते। साधारण धर्म अस्ति सक्षात्मता गुण समुल्लसितेन्दु बिंबत्वम बिंब प्रभाधरत्वम अकृत्रिम गंध्य हृदयत्वम च एते साधारण धर्माः त्रयः सन्ति। तद्वशात् मधु मुखयोः सादृश्यम अत्र आक्षिप्यते। एवं सादृश्यम अस्ति आक्षिप्तम, किंतु व्यतिरेकः वर्तते। मधुनि तृष्णाहरण कर्तृत्वं वर्तते, आनने तु तृष्णाहरण कर्तृत्वं नास्ति। यतोहि यः पदार्थः रमणीयः भवति स क्षणे क्षणे नवताम् उपैति, ततः तृप्तिः न भवति। एवं यूनाम् आननपानात् विरतिः न अभवत्, मधुपानात् तु विरतिः अभवत्। एवं आनने अत्र पुण्यैकलभ्यत्वं रमणीयत्वं लोकोत्तरत्वं यः धर्मः स धर्मः यत्र अनुक्तः अपि गम्यः वर्तते। अथवा तृष्णाहरण कर्तृत्व रूपः धर्मः मधुनि उक्तः, तृष्णाहरण कर्तृत्व धर्माभावः आननेषु अपि न इति पदेन उक्तः वर्तते। अतः तृष्णाहरण कर्तृत्वेन तृष्णाहरणाकर्तृत्वेन च अत्र व्यतिरेकः सिद्ध्यति। आननं मधुनः उत्कृष्टं वर्तते, तृष्णाहरणाकर्तृत्वात्। मधु आननात् अपकृष्टं वर्तते, तृष्णाहरणकर्तृत्वात्। मधु तृष्णां हृतवत्, अतः मधु विषया तृप्ति जाता, किंतु आनन विषया तृप्ति न जाता। यह पदार्थः लोकोत्तरः रमणीयः दुर्लभः भवति, तद विषये तृष्णा न कदाचिदपि अपसृता भवति। एवं अत्रापि श्लेषः वर्तते। तर्हि औपम्यं व्यतिरेकालंकारे यः भवति तत्क्वचित् वाच्यं शाब्दं भवति, क्वचित् आर्थं भवति, क्वचित् आक्षिप्तं भवति। तत्र आक्षेपः क्वचित् जयति निर्जयति इति पदप्रयोगेन भवति, क्वचित् च श्लिष्ट विशेषण सामर्थ्यात् भवति। एतत् प्रतिपादितम्। एवं अग्रे काव्यप्रकाशे उक्तं वर्तते अन्येपि भेदाः एवं ज्ञातुं शक्यन्ते, किन्तु से अनएव दिशा ते द्रष्टव्याः। अत्रेवादीनां तुल्यादीनां च पदानाम् अभावेपि श्लिष्ट विशेषणैः एव आक्षिप्ता उपमा प्रतीयते। एवं जातीयकाः श्लिष्टोक्ति योग्यस्य पदस्य पृथग् उपादाने अपि भेदाः संभवन्ति। श्लिष्टोक्ति योग्यस्य पदस्य श्लेषयुक्तस्य पदस्य क्वचित् पृथक्त्वेन उपादानं भवति, ते अन्येपि भेदाः भवन्ति। एवं विचारितम्। इत्थं काव्यप्रकाशे व्यतिरेकस्य 24 भेदाः प्रतिपादिताः। तो यः कश्चिदपि व्यतिरेकः भवेत् सर्वत्र उपमानापेक्षया उपमेये आधिक्यम् एव प्रतीयते। व्यतिरेक शब्दस्य अर्थ आधिक्यम् एतावदेव उक्त्वा विरम्यते।